नमो नमः। अहम् अकल्पिता सप्रे। इदानीं माध्यमिकपाठ्यक्रमे विद्यमानं द्वितीयभागस्य कर्तव्यनिष्ठा इति पाठस्य द्वितीयम् एकांशं पाठयामि। पूर्वम् अस्माभिः पठितं विना परिचयं प्रवेशं प्राप्तुं सन्यासी दौवारिकाय पारदभस्म दातुम् उद्युक्तः आसीत्। तदा दौवारिकस्य का प्रतिक्रिया इति अग्रे पठामः। द्वितीयः एकांशः। दौवारिकः वदति, हम हो कपटसन्यासिन्, हे छलाचारयुक्तसन्यासिन्, कथं विश्वासघातं, स्वामीवञ्चनं, स्वामिनः वञ्चनं, षष्ठीतत्पुरुषः च शिक्षयसि। सन्यासिनः विचारं ज्ञात्वा दौवारिकः क्रुद्धः। अतः सः सन्यासिनं निन्दापूर्वकं वदति। हम हो इति निन्दासूचकम् अव्ययं वर्तते। सः सन्यासिनं वदति, कथं रे स्वामेः विश्वासघातं, कृतघ्नतां वा तस्य वञ्चनाञ्च कर्तुं पाठयसि। ते केचन अन्ये भवन्ति ये उत्कोचलोभेन, उत्कोचस्य लोभः षष्ठीतत्पुरुषः, अनुचितधनलोभेन स्वामिनं वञ्चयित्वा प्रभोः वञ्चनां कृत्वा आत्मानम् अन्धतमसि, स्वयम् अन्धतमसि पातयन्ति। न वयं शिवगणाः तादृशाः। दौवारिक के कहने का आशय था, हम शिवगण यानी शिवाजी महाराज के अनुचर हैं। घूस लेकर स्वामी के साथ छल करने वालों में से हम नहीं। कर्तव्यनिष्ठ सेवक को ऐसी अनुचित शिक्षा मत दो। एषः पाठः नाट्यरूपमस्ति। अतः आवरणे विद्यमानाः सूचनाः तदनुसारं पठनीयाः। पठामः। सन्यासिनो हस्तं धृत्वा। दौवारिकः सन्यासिनः हस्तं गृह्णाति, तम् अन्यत्र नीत्वा पृच्छति च इति नाटयति। इतः तावत्। यहाँ आओ, सत्यं कथय, कः त्वं, कुतः आयातः, केन वा प्रेषितः। सन्यासी वदति, आवरणे सूचना अस्ति। सन्यासी कथं वदति, स्मित्वा इव, किञ्चित् हसित्वा सन्यासी वदति, अथ त्वं मां कं मन्यसे, तुम मुझे कौन समझ रहे हो। दौवारिकः, कस्य अपि अन्यस्य वा गूढ़चरं गुप्तचरं मन्ये। अत्र एवम् अवगच्छामः वयं यत् तदा अपि राज्ञां गुप्तचरविभागाः आसन्। तेषां च गूढचराः अन्यदेशं गत्वा तत्रत्यां राजव्यवस्थां ज्ञात्वा स्वमहाराजस्य राजनीतिकार्ये साहाय्यं कुर्वन्ति स्म। अतएव दौवारिकः सन्यासिनं गूढचरं मत्वा वदति, तदादेशं पालयिष्यामि प्रभुवर्यस्य। मम प्रभुवर्यस्य आदेशस्य पालनं कृत्वा त्वं दुर्गाध्यक्षस्य समीपे नयामि इति। आगच्छ दुर्गाध्यक्षसमीपे। दुर्गस्य अध्यक्षः दुर्गाध्यक्षः, दुर्गाध्यक्षस्य समीपे षष्ठीतत्पुरुषः। स एव अभिज्ञाय त्वया सह यथोचितं व्यवहरिष्यति। चलो, दुर्गाध्यक्ष के पास तुम्हें ले जाता हूँ। वो ही तुम्हें पहचान कर तुमसे ठीक बर्ताव करेगा। वाक्ये अस्मिन् त्वया सह इति उपपदतृतीया प्रयुक्ता। सन्यासी वदति, त्यज, न अहं पुनरायास्यामि।
आ उपसर्गेण सह या धातोः लुट् लकारः उत्तमपुरुषः एकवचनं। दयस्व दयस्व। दौवारिकः तम आकृष्य नयति। दौवारिक सन्यासी को खींचकर ले जाता है। अथ यावत् द्वारस्थस्तंभोपरि दीपस्य दीर्घः शब्दः अयम्। अस्य अर्थावगमनाय समासविग्रहं कृत्वा पठामि। द्वारे स्थितः द्वारस्थः उपपदतत्पुरुषः। द्वारस्थः स्तंभः कर्मधारयः। द्वारस्थस्तंभस्य उपरि षष्ठीतत्पुरुषः। अधः समायातः सम आ या धातोः क्त प्रत्ययः पुल्लिंग प्रथमा एकवचनम्। अथ यावत् द्वारस्थस्तंभोपरि दीपस्य अधः समायातः तावत् सन्यासिना उक्तम्। जब वो द्वार के पास स्थित स्तंभ के ऊपर लगे दिए के नीचे आ गया तब सन्यासी बोला। यहाँ एक अलग बात पर प्रकाश डालना चाहूँगी। तत्काले दीपव्यवस्था कथम आसीत् इति अवगन्तुं शक्नुमः। स्तंभेषु दीपान् ज्वालयन्ति स्म इति ज्ञायते। स्तंभस्य अधः आगतः सन्यासी अवदत्, दौवारिक अयि भो, पूर्वम् अपि कदा अपि अद्राक्षीः। अरे दौवारिक, पहले कभी भी मुझे देखा है? रात के समय अंधकार में ठीक से दिखाई नहीं देता, इसलिए जब दिए के नीचे आ गया तब सन्यासी ने दौवारिक को ये पूछा कि पहले उसे कभी देखा है, ताकि दीपक के प्रकाश में नजर आने से दौवारिक उसे पहचान सके। वाक्ये अस्मिन् पूर्वम् इति अव्ययं वर्तते। अद्राक्षीः इति क्रियापदं दृशधातोः लृङ्लकारस्य मध्यमपुरुषस्य एकवचनं। ततः दौवारिकः पुनः तं द्वे अपि विसर्गसन्धेः उदाहरणे पाठान्ते विसर्गसन्धीन् पठिष्यामः। निरीक्षमाणः निर ईक्ष शानच् प्रत्ययः पुल्लिंगस्य प्रथमा एकवचनम। हिंदी में अर्थ है देखता हुआ। करग्रहम् अपहाय अप हा धातोः ल्यप अव्ययम, हाथ की पकड़ को छोड़कर। नम्रीभूय नम्र च्वी रूपम भू धातुना सह ल्यप अव्ययम, विनययुक्त होकर। संस्कृत भाषायाः च्वी रूपम इति एकः विशेषः विद्यते। अभूत तद्भावे च्वी इति कथ्यते। अस्पष्टं स्पष्टं करोति तत् स्पष्टीकरणम्। अखण्डं खण्डीकरोति तत् खण्डीकरणम्। एतेषु रूपेषु ईकारः दीर्घ ईकारः अवलोक्यते सर्वदा। अत्रापि नम्री इति कृत्वा तस्य ल्यप् प्रत्ययान्तं रूपं कृतम् अस्ति, नम्रीभूय। प्रणमन् प्र उपसर्गेण सह नमधातोः शत्रुप्रत्ययः पुल्लिङ्गः प्रथमा एकवचनम्। उवाच वच धातोः लिट् लकारस्य प्रथमपुरुषस्य एकवचनम्। दौवारिक फिर से उसे देखता हुआ हाथ की पकड़ छोड़कर विनययुक्त होकर प्रणाम करते हुए बोला। पुनः तत् वाक्यं पठामि। ततो दौवारिकः पुनस्तं निरीक्षमाणः करग्रहम् अपहाय नम्रीभूय प्रणमन् उवाच। आह,
कथं श्रीमान् गौरसिंहः आर्यः? सः सन्यासी एव गौरसिंहः अस्ति इति ज्ञात्वा दौवारिकः क्षमायाचनां करोति। क्षम्यताम् अनुचितव्यवहारः। गौरसिंहः एव सन्यासी भूत्वा दौवारिकस्य परीक्षां कुर्वन् आसीत्। गौरसिंहः वदति, दौवारिक, मया बहुशः परीक्षितः। परीक्षधातोः क्तप्रत्ययान्तं पुल्लिङ्गप्रथमा एकवचनं। मया बहुशः परीक्षितः असि असधातोः लट्लकारस्य मध्यमपुरुषस्य एकवचनं। यथा योग्ये एव पदे नियुक्तः। उचित पद पर तुम्हारी नियुक्ति हुई है। त्वादृशाः एव प्रभूणां पुरस्कारभाजनानि भवन्ति। तुम्हारे समान लोग ही पुरस्कार के पात्र होते हैं। लोकद्वयञ्च विजयन्ते, और दोनों लोक को इहलोक परलोक जीत सकते हैं। अत्र लोकद्वयं नाम एकः लौकिकलोकः इहलोकः, द्वितीयः परलोकः अथवा यशस्लोकः। प्रथमे भौक्तिकलोके मनुष्यः सशरीरं सम्मानं प्राप्नोति। द्वितीये मरणोत्तरम् अपि यः मनुष्यः कीर्तिरूपेण जीवति सः तल्लोकम् अपि विजयते इति आशयः। एवं गद्यांशे अस्मिन् दौवारिकस्य कर्तव्यपरायणता विनिर्दिष्टा। अत्र पाठः समाप्तः। प्रश्नपत्रिकायां पाठस्य सारांशं लिखत इति प्रश्नः भवति। तदर्थम् अत्र कथारूपेण सारांशं कथयामि। पाठस्य कथारूपेण सारांशः। एकदा एकः सन्यासी अनिश्चितकाले विना परिचयपत्रं शिववीरस्य पार्श्वे गन्तुम् इच्छति। अपरिचितः कश्चित् विना निमन्त्रणम् आगतः इति कारणात् दौवारिकः शिववीरभवनं गच्छन्तं तं सन्यासिनं प्रतिवारयति। सन्यासिनां सर्वत्र प्रवेशः अस्ति इति उक्त्वा सः बलात् शिववीरभवनं प्रवेष्टुम् इच्छति। दौवारिकः नानुमन्यते। अतः सन्यासी दौवारिकाय पारदभस्म उत्कोचरूपेण दातुं प्रभवति। दौवारिकः असि, निर्धनः त्वं पारदभस्मना अपरिमितसुवर्णं प्राप्स्यसि इत्यपि सूचयति। कर्तव्यपरायणः दौवारिकः सुवर्णस्य लोभे न पतति, अपितु नियमानुगुणं तं सन्यासिनं दुर्गाध्यक्षस्य समीपे नेतुम् उद्युक्तः भवति। वस्तुतः सन्यासीवेषे गौरसिंहः एव दौवारिकं परीक्षते। दौवारिकस्य कर्तव्यनिष्ठां ज्ञात्वा सः तस्मै पुरस्कारं दातुमिच्छति। एवं कुत्सितमार्गेण धनार्जनं सर्वथा न करणीयम्। कर्तव्यनिष्ठः पुरुषः जीवने सम्मानं प्राप्नोति इति पाठस्य सारांशः। उद्देश्येषु अस्माभिः पठितं दौवारिकस्य चरित्रचित्रणं करणीयम्। अतः तस्य चरित्रं लिखामः। दौवारिकस्य चरित्रम्। दौवारिकः शिववीरस्य कर्तव्यनिष्ठः सेवकः अस्ति। विना परिचयपत्रम् आगतं सन्यासिनं सः यद्यपि प्रवेशं न ददाति, तथापि सः सन्यासी इति कारणात् तं प्रति आदरं प्रकटयति।
एवं दौवारिकः सत्शीलः अस्ति। पारदभस्मरूपेण उत्कोचः प्राप्यते चेदपि निर्धनः सन् सः दौवारिकः निर्लोभी तिष्ठति। नियमानाम् उल्लङ्घनं सर्वथा न करोति। स्वामिनिष्ठः सः महता धनेन अपि स्वामिनः वञ्चनं कर्तुं न प्रभवति। नम्रः कर्तव्यतत्परः दौवारिकः स्वामिनः विश्वासघातं न सहते। अतः तदा सन्यासिनं कठोरभाषणैः तिरस्करोति। सः प्राणान् अगणयन् जीविकां निर्वहति। कर्तव्यनिष्ठायाः पालनेन दौवारिकः जीवने साफल्यं लभते इति दौवारिकस्य संक्षिप्तं चरित्रम्। पाठस्य अस्य पठनसमये तदा तदा पदपरिचयः ज्ञातः, सन्धिविच्छेदः समासाश्च अधीताः अस्माभिः। तथापि भाषाविस्तारः इति पाठ्यांशे इदानीं सन्धिप्रकारान् तत्र अपि विसर्गसन्धिविषये विस्तरेण चिन्तयामः। पाठ्यपुस्तकस्य पृष्ठक्रमाङ्कः 17,100 117। तत्र क इति विसर्गसन्धिः अस्ति। आरम्भे सन्धीनां विषये किञ्चित् स्पष्टीकर्तुम् इच्छामि। सन्धिः वयं शब्दोच्चारणं कुर्मः। एकस्य वर्णस्य उच्चारणानन्तरम् अपरस्य वर्णस्य उच्चारणं, ततः तृतीयस्य चतुर्थस्य वर्णस्य इत्येवं क्रमेण शब्दोच्चारणं भवति। द्वयोः वर्णयोः उच्चारणयोः मध्ये अर्धमात्राकालाद् अपि अधिककालेन व्यवधानं यथा न भवेत् तथा उच्चारणं सन्धिः कथ्यते। वर्णानाम् अतिशयितः सन्निधिः सन्धिः। सन्धयः त्रिविधाः। स्वरसन्धिः, स्वरस्य स्थाने आदेशः स्वरसन्धिः, यथा इति, अपि, इत्यपि। द्वितीयः प्रकारः व्यञ्जनसन्धिः। व्यञ्जनस्थाने आदेशः, लोपः, व्यञ्जननिमित्तकागमश्च व्यञ्जनसन्धिः, यथा जगत्, ईश, जगदीश। अत्र तकारस्य स्थाने आदेशः जातः। तृतीयः प्रकारः विसर्गसन्धिः। विसर्गस्य स्थाने आदेशः, लोपश्च विसर्गसन्धिः। अस्मिन् भाषाविस्तारस्य अंशे केवलं विसर्गसन्धीनां विचारं कुर्मः। स्वर और व्यंजन के मेल से विसर्ग में जो विकार उत्पन्न होता है उसे विसर्ग संधि कहते हैं। पाठ्यपुस्तक में विसर्ग संधि के 4 प्रकार बताए हैं। उकारः इत्युक्ते उत्वं, रेफः ऋत्वं, लोपः, सकारः अथवा सत्वं। प्रथमः प्रकारः उकारः विचिन्त्यते। आदौ अकारात् परस्य विसर्गस्य अकारे मृदुव्यञ्जने च परे उकारो भवति। उकारे कृते गुणसन्धिः अवश्यं करणीयः। विसर्ग से पहले अ हो और बाद अ अथवा किसी भी वर्ग का तीसरा, चौथा, 5वां अक्षर हो या य, र, ल, व, ह हो तो विसर्ग को उ हो जाता है तथा प्रथम अ और उ मिलकर ओ यानी कि गुण हो जाता है। उदाहरणं वदामि। कः, अपि,
कोऽपि। क अ विसर्गः अ अ अ विसर्गस्य उ भवति अ। अस्यां स्थितौ उकारे कृते गुणसन्धिः कर्तव्यः, अतः अ उ ओ इति भवति। इदानीं पदम् अस्ति को अपि। अत्र ओ अ ओ इति भवति। सन्धिः भवति कः अपि कोऽपि। अस्य प्रकारस्य स्पष्टीकरणे मया एकं वाक्यं प्रयुक्तं। परे उकारो भवति। अत्रापि विसर्गसन्धेः उकारः अयं प्रकारः एव दृश्यते। यथा उकारो भवति, विच्छेदः कः? उकारः भवति। विसर्गस्य अग्रे भ इति पवर्गस्य चतुर्थम् अक्षरम् अस्ति, अतः विसर्गस्य उकारः जातः। उकारो भवति इति सन्धिः प्राप्तः। पाठगतानि अस्य प्रकारस्य उदाहरणानि वदामि। पाठपठनसमये विच्छेदाः प्रोक्ताः, अतः द्विरुक्तिदोषं निवारयितुम् अत्र केवलम् उदाहरणानि वदामि, न तु विच्छेदं करोमि। सन्न्यासिनोऽपि, अपरिचाययन्तोऽपि, दौव्वारिकोऽसि, ब्रह्मणोऽपि। इदम् अवधेयम् अत्र अव्ययसम्बन्धिनः विसर्गस्य उकारो न भवति। उदाहरणं पुनः अत्र, पुनरत्र। अस्मिन् उदाहरणे विसर्गात् पूर्वम् अनन्तरम् अपि अकारः वर्तते, तथापि विसर्गस्य उकारः न भवति। द्वितीये उदाहरणे प्रातः गच्छति, प्रातर्गच्छति। अत्रापि विसर्गात् पूर्वम् अकारः वर्तते, अनन्तरं मृदुव्यञ्जनं, तथापि उकारः न अभवत्, यतः द्वयोः उदाहरणयोः मध्ये पुनः प्रातः च इति अव्ययम् अस्ति। अव्ययसम्बन्धिनः विसर्गस्य उकारो न भवति इति स्मर्तव्यम्। विसर्गसन्धेः द्वितीयः प्रकारः रेफः। अ आ इत्येतौ वर्जयित्वा स्वरात् परस्य विसर्गस्य स्वरे मृदुव्यञ्जने च परे रेफः भवति। यदि अ आ के बिना किसी भी अन्य स्वर के बाद विसर्ग हो और उसके बाद कोई स्वर या वर्गों का तीसरा, चौथा, पांचवा वर्ण हो या य, र, ल, व, ह हो तो विसर्ग को र हो जाता है। उदाहरणं वदामि। मुनिः इति, मुनि र इति विसर्गस्य रेफः जातः मुनिरिति। अव्ययसम्बन्धिनः विसर्गस्य अपि रेफः भवति। उपरितनम् उदाहरणम् एव वदामि। पुनः अत्र, पुनरत्र। अत्र विसर्गस्य रेफः अभवत्। प्रस्तुतपाठे नियमस्य अस्य एकमेव उदाहरणं लभ्यते। पुनरायास्यामि एतदुदाहरणम् अस्य प्रकारस्य वर्तते। तृतीयः प्रकारः विसर्गस्य लोपः। अस्य इतोपि त्रयः विभागाः सन्ति। ते च प्रथमः विभागः आकारात् परस्य विसर्गस्य स्वरे मृदुव्यञ्जने च परे लोपो भवति। विसर्ग के पहले आ हो और उसके बाद कोई स्वर हो या
वर्गों का तीसरा, चौथा, पांचवा अक्षर हो या य, र, ल, व, ह इनमें से कोई अन्य वर्ण हो तो विसर्ग का लोप हो जाता है। यथा देवाः जयन्ति, देवा जयन्ति विसर्गः न तिष्ठति। द्वितीयः विभागः अकारात् परस्य विसर्गस्य अकारं वर्जयित्वा स्वरे परे लोपो भवति। विसर्ग के पहले अ हो, उसके बाद अ से भिन्न कोई भी स्वर हो तो विसर्ग का लोप हो जाता है। यथा सः एति, स एति। पाठगतसन्धिः कुत आयातः। विसर्गसन्धेः इतोपि एकः अन्यः प्रकारः ज्ञायते। तृतीयः प्रकारः एषः सः इत्यनयोः पदयोः विसर्गस्य अकारं विना यत्किंचिद् वर्णे परे अपि लोपो भवति। यदि सः और एषः इसके बाद अ को छोड़कर कोई अन्य स्वर अथवा व्यंजन हो तो विसर्ग का लोप होता है। यथा एषः गच्छति, एष गच्छति। पाठगतसन्धिः स एव। विसर्गसन्धेः चतुर्थः प्रकारः विसर्गस्य सकारः। क, ख, प, फान् वर्जयित्वा कर्कशव्यञ्जने परे विसर्गस्य सकारदेशो भवति। श, ष, स इत्येतेषु परेषु तु विकल्पेन सकारौ भवति। यदि विसर्ग के बाद च, छ, श हो तो विसर्ग का श, यदि ट, ठ, श हो तो विसर्ग का श, और यदि क, ख, त, थ, प, फ, स हो तो विसर्ग का स हो जाता है। यथा कः चौरः, कश्चौरः। पाठगतसन्धिः शिवगणास्तादृशाः, इतस्तावत्, कस्त्वम्। इत्थं पाठस्य द्वितीयः एकांशः विसर्गसन्धिश्च अद्य पठितः। अस्यैव पाठस्य इतोपि केचन व्याकरणबिन्दवः, बोधप्रश्नाः, पाठगतप्रश्नाश्च अग्रिमे विभागे चिन्तयिष्यामः। धन्यवादाः।